श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन् नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् भूतामृतत्वस्येषानः यदन्नेनाथिरोहति एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः आदोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्थौ दयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं वक्रामद् शासनानशने अभि तस्माद् विराड जायथ विराजो अधिपूरुषः स जातोऽत्यरिष्यथ पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वतः वसन्तो अस्यासीदाज्यम् ग्रीष्महित्मः शरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समिदः कृताः देवायत्यज्ञन्तन्वानाः अवध्नन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्याऋषयश्च ये तस्मात् यज्ञात् सर्वौदः संवृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मात् यज्ञात् सर्वौदः ऋचः सामानि जग्जुरे छन्दागुंसि जग्जुरे तस्मात् यजुस्तस्मानजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो जग्जुरे तस्मात् जाता अजावयः यत्पुरुषं व्रततुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु का भूरुबाधा उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य त्वैश्चः पभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षम् शेष्णोऽध्यौ समवर्तत पभ्यां भूमिर्दिशस्तोत्राद् तथा लोकागुम् अकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदन् यदास्थे दाता पुरस्ताद्यमुदा जहार सक्रप्रविद्वान् प्रदिशश्चतस्रजः त्वमेवं विद्वान् नमृत इह भवते अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं हिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्सम्भूत पृथिवे रथ आक्ष विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विदधद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् नमृत ह्य भवते अन्यः पन्था विद्यते हनाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् वरेर्थ्येनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋषं ब्राह्मं
देवं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे रेश्च ते लक्ष्मेश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् षण्णो अस्तुद्धिपते संचतुष्पते ॐ सहस्रशीर्षं देवं विश्वाक्षं भीष्मशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाग्नेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परोऽध्याता ध्यानं नारायणः परः यश्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकं हृदयं चाप्यसामकम् अधो निश्चावितस्यान्तेनाभ्यामुपरितिष्ठते कालमालाकलं भाति विश्वस्यायतनं महत् अन्तरगं जलाविस्वगन्धत्याघोषसन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो भुगा योग्रभुग्भवजन् तिष्ठन्नाहारमजरकविः हिर्यघोर्धमुदश्यायैरश्मयस्तस्य सन्ततः सन्तावयतु स्वं देहमापादफलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भवाश्वरः देवारशूकवत्तन्भीभीताभास्वत्यणूपमा तस्या आशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र प्रोक्षरः परमश्वराढ ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेथं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम्
भजरे गुरुचरणं मानस भजरे गुरुचरणं मानस भजरे गुरुचरणं Om
जय बोलो सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु ॐ